चक्षुषे नमो दिवे नमः पृथिव्यै। हरिः ओं। सर्वेभ्यः ब्राह्मणेभ्यो नमः। ॐ अशेषे हे परशते भवते पादमूले मया समर्पितां इमां सम्पत्नीं दक्षिणां यत्किञ्चित् यथोक्तदक्षिणामिव ताम्बूलं च स्वीकृत्य मदीयां विज्ञापनाम् अवधार्य वेणुगोपालस्वामिनालयस्य प्रथमतः अद्यवर्ष विश्वावसुवर्ष कृत्तिकामासि वृश्चिकमासि भानुवासर शुभदिने विशेष आदित्यवन्दन सकलकर्मणि भक्तजनानां सहित आदित्यवन्दनकर्मणि निर्विघ्नप्रसमाप्तिद्वारा सर्वेषां लोकजनानां बहुसौख्यप्रप्राप्तिद्वारा लोकस्य सुवृष्टिप्रप्राप्तत्वं विशेषेण भारतदेशस्य सर्वजनानां बहुसौख्यप्रदामनः सन्तोषमेव प्राप्तिद्वारा सकलक्षेमार्थं विद्यामनुष्याणां बालकानां शिशूनां विद्यार्थिनां महोन्नतविद्याभागप्रसिद्धर्थं उद्योगमनुष्याणाम् उन्नत उद्योगे प्राप्तर्थं व्यापारमनुष्याणाम् अमोघलाभकरव्यापारप्राप्तर्थं लक्ष्मीकराक्षरित्यर्थं कन्यकानां युवतीनां सकलक्षेमार्थं वधूवर कन्यकानां वराणां शीघ्रमेव विवाहाय सुखरामप्राप्तर्थं नूतनदम्पतीनां च सत्पुत्र जीवत्गुणसुपुत्राप्राप्तर्थं सन्तानप्राप्तर्थं श्री छाया सुवत्सराम्बा समेत श्री सूर्यनारायणस्वामिप्रसादेन सर्वाभीष्टसिद्ध्यर्थम् अनेकविध वैदिकमार्गस्य भक्तिमार्गस्य भक्तजनाहृदयस्य भगवच्चिन्तनादिविषये प्राप्तर्थं समर्थदेवतानां श्रीकृष्णवेणुगोपालस्वामिनां समर्थदेवतानाम् अचञ्चला भक्तिज्ञानवैराग्यवज्रवजेन्द्रसिद्ध्यर्थम् अद्य मास अद्य वर्ष अद्य मास कृत्तिकामासि विशेष भानुवासरदिने श्री सूर्यनारायण स्वरूप आदित्यग्रह प्रीत्यर्थं नित्यकल्या नित्यमङ्गलप्राप्तिद्वारा सर्वाभीष्टसिद्ध्यर्थं सकलक्षेमार्थं वेणुगोपालस्य वर्तमान धनुर्मास विशेष वैभवस्य अति उत्साहमेव जनाकर्षण धनाकर्षणद्वारा भक्तजनानाम् आगतस्य अमोघ भक्तजनानाम् आगतप्राप्त्यर्थं भक्तजनानां सन्तोषमेव सकलविध वेणुगोपालस्वामिनां परिपूर्ण अनुग्रहप्राप्तं सुखसौकर्य दर्शनादिविषये प्राप्त्यर्थं सर्वाभीष्टसिद्ध्यर्थम् आलय अर्चकानाम् उपकन्या सर्वेषां सेवकानां निर्वाहमनुष्याणां तत्तत् गृहे तत्तत् सककुटुम्बानां क्षेमत्यैके आलय भक्तजनानां गृहे नित्यकल्याणप्राप्त्यर्थम् अस्मिन् दिने विश्वावसु वर्ष कृत्तिकामादि भानुवासदिने आदित्यवन्दन कर्मकर्तं योग्यतादित्यं भवत्यनुग्रहाणां योग्यतादित्यरस्तु। आरम्भमुहूर्ताथवा मुहूर्ताध्याये सर्वविघ्नोपशान्तये। ओं नमो तदेव लग्नं दिनं तदेव धारावलं मन्दवलं तदेव विद्यावलं देवलं तदेव लक्ष्मीपदे देहे अन्ते कल्पनामि करिष्यमाणस्य कर्मणः आदित्यवन्दनकर्मणः निर्विघ्नप्रदमात्मानः आदौ विज्ञेत्रपूजां करिष्ये विज्ञेत्रपूजां करिष्ये मौमकस्य गणानां त्वा गणपतिकुम्भवामहे कविन्दवेणामहत्तमत्तमं जय गोरिमट्टे सुराधनं। ॐ तत्पुरुषाय वक्रतुण्डादेवी तन्नो दन्ति प्रचोदयात्। श्रीं ह्रीं ह्रीं ग्लौं मङ्गलपदये वर भरत सर्वजनम्य प्रमाणयत्वागास्मिन् वेणुगोपालस्वामालये प्राचीनरजतबिम्बे आवागयामि गणपतये नमः। रत्नसिंहासनं समर्पयामि पादयोः पाद्यं समर्पयामि अर्घ्यं समर्पयामि आचमनीयं समर्पयामि भूर्भुवस्सकां समर्पयामि दानानन्तरम् आचमनीयं पश्चात् पूर्वीरात्मापनार्थं च अक्षतां समर्पयामि दिव्यपरिमलगन्धां धारयामि गन्धद्वापने हरिद्रां समर्पयामि अक्षतां समर्पयामि पुष्पमालयां समर्पयामि पुष्पैः सम्पूजयामि। ॐ शुभदा कपिलाय मां लम्बोदरामाविद्यनाथां विनायकां बालचित्राङ्गजानामकरुणामभुत्प्रकन्नामेरम्बामः स्कन्दपूर्णाग्रेयः सर्वदेवानां धूपोऽयं दधिकृत्यधां धूपमात्रापयामि महागणपतये नमः। धूपमात्रापयामि प्रत्यक्ष दीपं दर्शयामि धूपदीपान्ते महाप्रत्यगभागात्मुच्यते महागणपतये नमः। समर्थमलालक्ष्यमात्म समर्थमङ्गलप्राप्तते समर्थदीपज्योतिः रक्षामहे। अवोभात समर्थ दुरितक्षयद्वारा श्री परमेश्वर आज्ञया परमेश्वर प्रीत्यर्थं शुभे सोमने मुहूर्ते अद्य ब्रह्मणः श्रीपरार्थे श्वेतवराकल्पे वैवत्वरमन्वन्तरे अष्टाविंशतमे कलियुगे प्रथमे पादे जम्बूद्वीपे भारतवर्षे भरतखण्डे मेनोः दक्षिणे वाप्येतकाब्दे अस्मिन् वर्तमाने भावकालिके प्रभवादि षष्टिसंवत्सराणां मध्ये विश्वावसु नाम संवत्सरे दक्षिणाग्ने शरदृतौ वृश्चिकमासे। कृत्तिकामासे शुक्लपक्षे दशम्यां दिवसो भादरः वासरस्तु भानुवासरयुक्तायां उत्तरप्रोष्टपदा नक्षत्रयुक्तायां शुभनक्षत्र शुभयोगकरणे मङ्गलकर विशेषेण विशिष्टायामस्यां शुभयोगो श्री छाया सुवत्सराम्बा समेत श्री सूर्यनारायण स्वामी सावरत्तं सूर्यनारायण स्वामी श्रीतत्तं सूर्यनारायण प्रसादेन एतेषां पूर्ववत् अनुज्ञा सङ्कल्पितप्रकारेण आदित्यवन्दनकर्मणि निर्विघ्नप्रसमात्मानः भक्तजनानां सहित आदित्यवन्दनकर्म करिष्ये तदङ्गं कलशपूजां च करिष्ये। अपोपस्तस्य महागणपतेव समस्तोपचारान् समर्पयामि। कामभक्तिराजके अस्मिन् कुम्भे सकलतीर्थाभि वरुणध्यायामि वरुणाय नमः। आसनादि समस्तोपचारान् वरुणाय नमः सेवा धरोमे मां तीर्थराजा भगवान् वरुणदेवताभ्यो नमः। ॐ राजस्पोषाकजमानस्य सन्तु अधिदेवता प्रत्यधिदेव्यां श्री आदित्यग्रहं सूर्यनारायणस्वामिनं ध्यायामि। नारायणाय विद्महे वासुदेवाय मे तन्नो विष्णुः प्रचोदयाः ते महादेवीन विद्महे विष्णुपत्नी आवागयामि पुरुषदेवेदं यद्भोजं यच्चपद्यं धाम तत्त्वच्चेदानः यदन्ते महानिरोगदी रत्नसिंहामप्यामि एतावानस्य महिमा कर्पूरसाम्बलमप्यामि। ॐ ஆகாமல் ஒரு 9 மாதத்துக்கு இருந்தால் உடனே சுகப்பிரசவமாகி நிரூபிச்சிருக்காரு. இது நிரூபிச்சிருக்காங்க. அந்த மாதிரி அதை முறையாக பண்ணணும். அதே மாதிரி 5 மாதமாக இருக்கும்போது அவளை பக்கத்தை வச்சுட்டு இந்த மாதிரி பண்ணால் அபாஷம் ஆகிடும், அதுவும் ஆகும். அந்த மாதிரி பண்ணால் கொஞ்சம் காலத்துக்கு பண்ணால் அவளுக்கு பிரித்து நிவர்த்தியாகி இதுவும் ப்ரூவ் கிடைக்கும். அவ அப்பா வந்து இதை வந்து பண்ணி காமிச்சு நிரூபிச்சிருக்காரு. ஒருத்தருக்கு ரொம்ப நாளா வந்து பிடிச்சு இருந்தவங்க எங்க மாமனாரும் அவரும் போய், எங்க மாமனார் அத்தா தான், 2 பேரும் போய் குறையற்ற ஒரு 11 வாரமாக சூரியனுக்காக போய் பண்ணி ஞாயிற்றுக்கிழமையில அந்த அவருக்கு தீராத பிடிச்சு சரியாகி நல்லா இருக்கு. இந்த மாதிரி அவர் வந்து இந்த காலத்தையும் சொல்ல முடியுமா தெரியாது, நகலாவே அப்படிதான் காலம். அது போயிருந்தாரு மாமா அப்பா மழை பெய்யும் தான் பெய்யுமா, அந்த மாதிரி ஒரு அதிர்ஷ்டம் அவர். எல்லாரும்.